तद्ब्रह्मणीश्वरमनन्तमशेषभूतम् गोविन्दमादिपुरुषं तमहं भजामि। मायाहि यस्य जगदन्तशतानि सूते तन्मुञ्यतद्विषयवेण विहायमाना सत्त्वावलम्बि परसत्त्वविशुद्धसत्त्वम् गोविन्दमादिपुरुषं तमहं भजामि। आनन्दचिन्मयरसप्रमयामनस्तु यत्प्राणिनां प्रतिफलं स्मरतामुपेत्य लीलायितेन भुवनानि न यक्षजस्व गोविन्दमादिपुरुषं तमहं भजामि। भूलोकनाम्नि जगामि तले च तस्य देवी महेश हरिनामसुतेषु तेषु ते ते प्रभावनिचया विहिताश्च येन गोविन्दमादिपुरुषं तमहं भजामि। सृष्टिस्थितिप्रलयसाधनशक्तिरेका शायेन्द्रयस्य भुवनानि विवर्ति दुर्गा इच्छानुरूपापि यस्य तदेष्टते सा गोविन्दमादिपुरुषं तमहं भजामि। क्षीरं यथा नदीविकारविशेषयोगात् सञ्जायते नैवतं प्रदगस्ति हेतोः यथा समुपैति गोविन्दमादिपुरुषं तमहं भजामि। दीपाशिरेव शान्तरमभ्युपेत्य दीपायते विवृतहेतुसमानधर्मा यस्याग्रदेव हि च विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि। विस्मयोगा निद्रामहन्तगणगण्डसरोमकूपः आधारसत्यमवलम्ब्य परां स्वमूर्तिं गोविन्दमादिपुरुषं तमहं भजामि। यस्यैकनिष्ठितकालमकावलम्ब्य जीवन्ति लोकमिलता जगदन्दनाथः विष्णुर्महांसैकयस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि। भासान्यथा स्वसकलेषु निजेषु तेजः श्रियं प्रियत्प्रकटयत्कपितत्वगत्रा ब्रह्माय एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि। यत्पादपल्लवयुगां विनिहाय कुम्भा तन्ते प्रणामसमये स गणाधिराजः विघ्नानि हन्तुमलमस्य जगत्त्रयस्य गोविन्दमादिपुरुषं तमहं भजामि। अग्निर्महीयनमं मरुद्धिजश्च कालस्तथात्ममनसीति जगत्त्रयाणि यस्मात् भवन्ति विभवन्ति विसन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि। यश्चक्षुरेश सविता सकलगणानां राजा समस्तसुरमूर्तिरशेषतेजः यस्यायासंसङ्गतकालचक्रो गोविन्दमादिपुरुषं तमहं भजामि। धर्मोतपापनिचयश्रुतयस्तपांसि ब्रह्मादिकीटपतवावतयस्य जीवः यस्तक्रमक्रविभवः प्रकटप्रभावः गोविन्दमादिपुरुषं तमहं भजामि। यस्मिन्द्रगोपपतयेन्द्रमहोसकर्मा बन्धानुरूपफलभाजनमातनोति कर्माणि निर्द्रहति किन्तु च भक्ति वाचा गोविन्दमादिपुरुषं तमहं भजामि। यं क्रोधकामसहजप्रलयादिभीतिः वात्सल्यमोहगुरुगौरवसेव्यभावै सञ्चास्य सदृशं तनुमापुरेते गोविन्दमादिपुरुषं तमहं भजामि। श्रिया कान्ता कान्ता परमपुरुषा कल्पतरवो द्रुमा भूमिस्चिन्तामणि गणमणितोऽयममृतम् कथानां नाट्यं गमनपि वंशी प्रियसखी चिदानन्दं ज्योतिः परमपि तत्त्वस्यादमपि च सा यत्र क्षीराब्धिश्रवति सुरभिर्यश्चु महान् निमेषाघाख्यो वा भजति न
गोलोकमिति यम् विदन्तस्ते सन्तासिति विरलाचारा कतिपये हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे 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 कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। श्री लक्ष्मी नरसिंह भगवान की जय जय।